इस समय मैं ग्राम देवता सेन जी के मंदिर, माँ भगवती के मंदिर में स्थित हूँ। माँ भगवती को प्रणाम करते हुए सर्व मंगल मंगले शिवे सर्वार्थ साधिके शरणे त्र्यंबके गौरी नारायणी नमस्ते। ओम जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा धात्री स्वाहा स्वधा नमस्ते। या देवी सर्वभूतेषु शक्तिरूपेण सत्ता नमः तस्यै नमः तस्यै नमः तस्यै नमः नमः। या देवी सर्वभूतेषु प्रकृतिरूपेण सत्ता नमः तस्यै नमः तस्यै नमः तस्यै नमः नमः। या देवी सर्वभूतेषु सृष्टिरूपेण सत्ता नमः तस्यै नमः तस्यै नमः नमः। या देवी सर्वभूतेषु ज्ञानरूपेण सत्ता नमः तस्यै नमः तस्यै नमः नमः। या देवी सर्वभूतेषु भक्तिरूपेण सत्ता नमः तस्यै नमः तस्यै नमः नमः। या देवी सर्वभूतेषु मायारूपेण सत्ता नमः तस्यै नमः तस्यै नमः नमः। या देवी सर्वभूतेषु सर्वरूपेण सत्ता नमः तस्यै नमः तस्यै नमः नमः। श्याम जी का प्रवेश, श्याम जी की धुनी है। यहाँ पर देवता नाचते हैं और यहाँ पर वैशी भी लगती है। पुजारी जी यहाँ पर दर्शक लोग के बाद, दर्शन के बाद अब हम घर को चलते हुए जय जय श्याम जी, श्याम जी के दरबार में दिया जाना है। हे श्याम राजा तुम्हारी जय हो। जय बोलो श्याम राजा की, भगवती मैया की जय।